संस्कृतकविसम्मेलनस्य अस्य आरम्भात् पूर्वम् उपक्रमभाषणार्थम् अस्याः कान्तूर्शालायाः वरिष्ठनिदेशकाः आचार्याः मुरलीमाधवन् महोदयाः सादरम् अधुना प्रार्थ्यन्ते अस्माभिः। चित्ते मे स्फुरदादिदं पुररिवो विश्वैकसम्मोहनम्। परमपूजनीयाः अनन्तपुरस्थ श्रीशङ्करमठाधिपतयः श्रीमन्तः परिव्राज तिलकायमानाः अच्युतभारती तीर्थपादाः अखिल भारत संस्कृत कवि सम्मेलनस्य अस्य उद्घाटकाः परमश्रद्धेयाः महाकवि इत्यादि बहुबहुमतिभिः विभूषिताः नाना दर्शन शास्त्र पारंगताः सहृदयधुरीणाः प्रोफेसर अभिराज राजेन्द्र मिश्र महाभागाः कवि सम्मेलनस्य आध्यक्ष्यम् अलङ्कुर्वाणाः आधुनिक कविवर्गे धुरीस्थिताः आधुनिक अलंकार शास्त्र प्रणेतारः कुलपतिचराः प्रोफेसर राधावल्लभ त्रिपाठी महाभागाः अद्यतनीय कार्यक्रमे मुख्य अतिथित्वेन कान्दळूर शालाया आमन्त्रिताः प्रोफेसर सुब्बरायुडु महाभागाः एते वेदान्तादि बहुषु दर्शनेषु कृतश्रमाः सन्ति, परन्तु कोमलां काव्याङ्गनाम् अनुकूलयति इति महान् आश्चर्यः। अधुना एते राष्ट्रीय संस्कृत संस्थानस्य केन्द्र संस्कृत विश्वविद्यालयस्य प्राभारी कुलपतित्वेन एते विराजन्ते। पद्मश्री प्रभृति नानोपाधिभिः पुरस्कृताः वर्तन्ते अस्माकं कविकुलगुरुः डॉक्टर रमाकान्त शुक्लमहाभागः। कविमूर्धन्यानाम् एतेषां भाति मे भारतम् इत्यादि प्रसिद्धकाव्यरत्नानि श्रोतुं वयं समुत्सुकाः वर्तन्ते। प्रोफेसर राजाराम शुक्ला, प्रोफेसर मधुसूदन पेन्न, प्रोफेसर राधाकान्त ठाकुर प्रभृतयः यदि प्रतिशीर्षं यदि नाम वच्मि तद् महाप्रयासः वर्तते। सर्वे अत्र आगताः कविवर्याः, अत्र कविसम्मेलने सन्निहिताः कविवराः सर्वे काव्यमण्डले श्रद्धास्पदं योगदानं कृतवन्तः इति वयं जानीमः। यथा कवीश्वरैः नीलकण्ठ दीक्षितैः उक्तं स्तोतुं प्रवृत्ता श्रुतिरीश्वरं हि न शाब्दिकं प्राह न तार्किकं वा ब्रूते तु तावत् कविरित्यभीक्ष्णं काष्ठा परा सा कविता ततो नः। अत्र समागतान् सर्वान् कविवरान् साष्टाङ्गं नमस्करोमि। प्राचीन कान्दळूर शाला नाम विश्वविद्यालयः घृष्टोः पूर्वं सप्तदशकात् आरभ्य घृष्टोरनन्तरं षष्ठशताब्दी पर्यन्तं यावत् दाक्षिणात्य नलन्देति प्रसिद्ध्या तिरुवनन्तपुरे विराजमाना आसीत्। कालगत्या अस्य विनाशः ईशवीये सप्तमदशके शतके पूर्णतां गत इति इतिहासकाराः अभिप्रयन्ति। अस्य विश्वविद्यालयस्य पुनरुद्घाटनम् अधुना आरब्धं वर्तते। पुनरुत्थानम् अधुना आरब्धं वर्तते। स्तरत्रये
त्रिषु स्तरेषु स्तरत्रये क्रियमाणस्य अस्याः नवोत्थानपद्धतेः प्रथमस्तरे कान्दलूर्शाला इत्येव नाम्नी एका संस्था अधुना प्रतिष्ठापिता वर्तते। प्राचीन भारतीय विज्ञानमण्डले स्नातकोत्तर शोधादि विभागेषु पाठ्यपद्धतयः आविष्कृताः सन्ति। प्राचीनं नवीनं च भारतीय विज्ञान प्रपञ्चं मिथः तोलनेन अन्तर्वैज्ञानिक बहुवैज्ञानिक मातृकाम् अवलम्ब्य अन्तर्भाषा बहुभाषा माध्यमेन गवेषणमण्डले नूतनां सरणिम् उद्घाटयितुं विद्वांसः संस्थायाम् अस्यां प्रयतन्ते। प्राचीनशालायां वेदाः वेदाङ्गानि दर्शनानि पुराणानि काव्य नाटकादीनि अलङ्कारशास्त्र नाट्यशास्त्रादयः साङ्केतिक रङ्गकलारूपाणि वास्तुविद्या आयुर्वेदः गणितं ज्योतिषशास्त्रम् आयोधनकलाः नौकाविज्ञानं वृक्षायुर्वेदः गजायुर्वेदः इत्यादयो बहवो विषयाः पाठिताः दरीदृश्यन्ते। एशिया भूखण्डान्तर्गत विविध राष्ट्रेभ्यः विद्यार्थिनः पठनं पाठनं च कुर्वन्तः आसन्निति चरित्रपुस्तकेषु शिलाशासनेषु कॉपर प्लेट इत्यादिषु च दरीदृश्यन्ते। कान्दलूर् मर्यादा कान्दलूर् डिसिप्लिन् एव तस्मिन् काले दक्षिणापथे आदृता आसीत् इति शिलाशासनेषु कान्दलूर्शालायाः महत्त्वं सुस्पष्टं रेखाङ्कितं वर्तते। कान्दलूर् विश्वविद्यालयस्य पुनरुद्धारणे बद्धपरिकराः कटिबद्धाश्च वयं समेषां संस्कृतपण्डितानां कवीनां च साहाय्यम् अभ्यर्थयामः इति विरमत्ययं जनः। नमस्ते। अद्य कान्दलूर्शालया समग्रे भारते काश्मीरादारभ्य केरलपर्यन्तं ये प्रथिताः कवयः सन्ति तेषां प्रतिनिधिरूपेण तेषां मध्यात् कांश्चन समाहूय काचन कविसभा आयोज्यते। भारतराष्ट्रस्य स्वातन्त्र्यलब्धेः परं 75तमः संवत्सरः अधुना प्रवर्तते इति वयं सर्वे जानीमः। अस्मिन् अवसरे समग्रस्य भारतस्य यथा एकस्मिन् मण्डपे समावेशः स्यात् यथा वा भारतराष्ट्रस्य अखण्डता उच्चैस्तरां घोषिता स्यात् तथा कान्दलूर्शालया कार्यक्रमोऽयम् आयोज्यमानः वर्तते। किञ्च श्रावणपूर्णिमायाः आरभ्य 7 दिनानि यावत् संस्कृतसप्ताहोत्सवः सर्वत्र संस्कृतप्रणयिभिः आघुष्यते। तदपि कविसम्मेलनस्य निमित्तमस्ति। अपि च केरलेषु श्रोणोत्सवो नाम ओणोत्सवम् ओणम् इति कश्चित् महोत्सवोऽपि येषु एव दिवसेषु प्रचलति। तदेतत् हृदयं स्वातन्त्र्यलब्धेः 75तमवर्षस्य प्रोल्लासनं संस्कृतसप्ताह आचरणं श्रोणोत्सवः एतत् हृदयं निमित्तीकृत्य इदमिदानीम् आचार्यैः वरिष्ठनिदेशकैः तुल्यमाधवमहोदयैः यथा प्रस्तुतं तथा विद्यमानया कान्दलूर्शालया इयं सभा कविताप्रस्तुतिसभा समायोज्यते। अस्मिन् अखिलभारत संस्कृतकविसम्मेलने अस्मदामन्त्रणं पूजीकृत्य समुपतिष्ठमानाः सन्ति अभिवन्द्याः सन्यासिविद्याः श्रीकरणाः श्रीमदच्युतभारतीन्द्राः
ते श्रीमद्भागवतशास्त्रे महाविद्वांसः कवयश्च सन्ति। तेभ्यः श्रीचरणेभ्यः अद्य शान्तनूरुशालया समायोज्यमानायामस्यां सभायां शालायाः प्रतिनिधिर्भूत्वा अहं साष्टाङ्गप्रणामपूर्वकं स्वागतम् उदीरयामि। श्रीचरणाः महा स्वागतम्। सम्पूर्णानन्दविश्वविद्यालयस्य भूतपूर्वकुलपतयः कविसार्वभौमाः इक्षुगन्धा अतिराज यशोभूषणम् इत्यादीनि बहूनि महान्ति काव्यानि प्रणीय गैर्वाण्याः आराधनं सद्रुवांसः लब्धसंस्कृतसाहित्य अकादमी पुरस्काराः पुनरपि अनेक पुरस्कारप्राप्ताः पद्मश्री बिरुदेन भारतराष्ट्रेण सभाजिताः प्रोफेसर् अभिराज राजेन्द्रमिश्राः महाकवयः इमां कविसभाम् अनुगृहीतुमत्र समुपस्थिताः सन्ति। अस्मदाह्वानम् अङ्गीकृत्य काव्यसभायाः अस्याः उद्घाटनं ते विधास्यन्ति इति वयम् इच्छामः। एते हिमाचलप्रदेशे शिम्ला स्थाने निवसन्ति। तेभ्यः परमेण आदरेण स्वागतं व्याहर्तुमिच्छामि। आचार्याः तुभ्यं स्वागतम्। राष्ट्रीयसंस्कृतसंस्थानस्य भूतपूर्वकुलपतयः बहूनां विद्वत्प्रशंसितानां निबन्धानां रचयितारः, बहूनां ग्रन्थानां प्रणेतारः, सन्धानम् इति काव्यं विरचय्य संस्कृतसाहित्य अकादमी पुरस्कारं प्रपेदानाः श्रीमन्तः आचार्याः राधावल्लभत्रिपाठिचरणाः कविसदसि अध्यक्षस्थानम् अलङ्करिष्यन्ति इति अस्मदाशा। एते मध्यप्रदेशीयाः। तेभ्यः सविनयं स्वागतं व्याहर्तुमिच्छामि। आचार्याः भवद्भ्यः स्वागतम्। देहलीस्थस्य केन्द्रीयसंस्कृतविश्वविद्यालयस्य कुलपतिपदे विराजमानाः परमादरणीयाः आचार्याः विद्वांसः प्रोफेसर् सुब्बरायुडु महोदयाः सभायामस्याम् अस्मदाह्वानम् अङ्गीकृत्य विशिष्टातिथित्वेन समुपस्थिताः सन्ति। तेभ्यश्च महता आदरेण स्वागतोक्तिं व्याहरामि। आचार्याः भवद्भ्यः स्वागतमस्तु। पद्मश्रीसम्मानिताः संस्कृतराष्ट्रकविः इत्युपाधिना समादृताः सुविदिताः कविसार्वभौमाः श्रीमन्तः आचार्याः रमाकान्तशुक्लमहोदयाः अत्र सन्निहिताः सन्ति। काव्यप्रस्तावकानां मध्ये पुष्पलता परिवृतो राजवृक्ष इव विराजन्ते। तेभ्यः सहर्षं स्वागतं व्याहरामि। आचार्याः भवद्भ्यः स्वागतम्। एवम् अन्ये च ये कवयः अस्माभिराहूताः सर्वे ते कवीनां गणनाकाले प्रथमगणनीयाः एव सन्ति। तेभ्यः सहर्षं सादरं प्रत्येकं स्वागतवचनानि विनिवेद्यन्ते। ये च अस्यां सभायां सहृदयाः समुपस्थिताः सन्ति। कथन्नाम तानन्तरेण सहृदयान् विना कवीनां शोभा भवति। दर्पण अभावे मुखसौन्दर्यं विद्यमानमपि कथं प्रतिफलेत्। अतः आपरितोषात् विदुषां न साधु मन्ये प्रयोगविज्ञानम् इति कविवाक्यं मनसि कृत्य विदुषां सहृदयानां भावुकानां सर्वेषामेव प्रत्येकं स्वागतम् आचक्ष्महे। स्वागतं भवद्भ्यः सर्वेभ्यः। अतः अस्यां सभायां श्रीमन्तः कविविद्वत्कुलपतयः
प्रोफेसर राधावल्लभ त्रिपाठी वर्याः प्रार्थ्यन्ते। आस्ते भारतमध्यदेशनिलयः यः शासनेऽप्यग्रणीः योगे संस्कृतरागिणां हृदि लसन् साहित्यकार अग्रिमः तन्त्वामद्य निवेदये कविसभामध्यक्षपीठस्थितः वाक्यैः कैरपि कैरवप्रतिभटैः शोभायमानं क्रियात् श्रीमन्तः राधावल्लभत्रिपाठिवर्याः भवन्तः अध्यक्षभाषणं कृत्वा अस्मान् अनुगृह्णन्तु सभामिमाम् अलङ्कुर्वन्तु इति सम्प्रार्थये। आचार्य मम स्वरः श्रूयते? श्रूयते श्रूयते श्रूयते। सर्वेभ्यो नमो नमः। दर्शनमपि अस्ति। परमपूज्येभ्यः स्वामीपादेभ्यः श्रीमदच्युतभारतीभ्यः सादरं प्रणामाञ्जलिं समर्पयामि। सर्वेभ्यः समुपस्थितेभ्यः सुरभ्यः सहृदयेभ्यः नमस्कृतिं करोमि। महानयं प्रमोदस्य अवसरः यत् कविसमवायोऽयं समायोज्यते। कलातुरशाला अत्यन्तमेव शोभनम् उपक्रमं करोति। अस्याः संस्थायाः पुनरुद्धारः यः विहितः सः महान् खलु क्षणः वर्तते, उत्सवः वर्तते अस्माकं वर्तमानकालस्य। जानन्त्येव भवन्तः यत् स्वतन्त्रतायाः अमृतमहोत्सवोऽपि आयोज्यते अस्माकं देशे। सम्पूर्णेऽपि वत्सरे अयं महोत्सवः प्रचलेत्। तथैव समग्रेऽपि भारते विदेशेष्वपि नैकेषु देशेषु न केवलं भारते अपि तु नेपाले वा पेरिस् नगरे वा संस्कृतमहोत्सवः आयोज्यते। अस्माकं मित्राणि सन्ति अत्यन्तमेव श्रेष्ठाः वरिष्ठाः विद्वांसः विलियोजा महोदयाः। ते प्रतिवर्षं पेरिस् नगरे संस्कृतमहोत्सवम् आयोजयन्ति। अयमपि अन्ताराष्ट्रीयः महोत्सवः किल वर्तते संस्कृतमहोत्सवः। यथा अमृतमहोत्सवः स्वतन्त्रतायाः संस्कृतमहोत्सवः देशे वा विदेशे वा मान्यते, तथैव अयमपि महान् खलु उत्सवः वर्तते यत् कलातोरशालायाः पुनरुद्धारः दृष्ट्या वर्धते। भवान् भूयो भूयो मम वर्धापनानि। एवमेव उत्सवशृङ्खलेऽयं प्रवर्तताम्। अस्यां शृङ्खलायां भवद्भिः अयं यः कविसमवायः समायोजितः सः उत्सवादुत्सवान्तरं वयं नीताः इति हर्षस्य विषयः। वस्तुतः अस्माकं जीवनदर्शने समग्रमेव मानवजीवनम् उत्सवः वर्तते। आनन्दाद्येव खल्विमानि भूतानि जायन्ते आनन्दं प्रयन्त्यपि संविशन्ति चेति। आनन्दादेव वयम् उद्गताः आनन्दं प्रति वयं सरामः इति अस्माकं ऋषयः आमनन्ति। एवमेव जीवनम् उत्सवमयं जायेत। एवमेव च कविसमवायाः भवन्तु। एवमेव कलातोरशाला नैकान् कार्यक्रमान् आयोजयेत्। यथा नानाशास्त्राणि अत्र पाठ्यन्ते, नवीनाः विषयाः अत्र उपस्थाप्यन्ते इति तथैव पुनः पुनः अस्य भूयोऽपि समुन्नतिः सञ्जायताम् इति अहं कामये। अस्य कविसमवायस्य अत्यन्तमेव शोभनं माङ्गलिकं च शोभनः माङ्गलिकश्च आरम्भः समारम्भो वा सञ्जातः शङ्कराचार्यविरचित सौन्दर्यलहरी पद्यत्रयी गानेन काव्य अपूर्वा स्वरलहरी प्रससार मङ्गलं च विहितम्। ओणं पर्वापि विद्यते। उत्सवानाम् अस्मिन् काले समग्रेषु केरलदेशेषु ओणं पर्व समायोज्यते। मम भूयो भूयः पुनः पुनः वर्धापनानि भवन्तु। एवमेव उत्सवाः अस्माकं प्रदेशे, अस्माकं देशे, अस्माकं नगरेषु सर्वत्र आयोज्येरन् इति भूयः भूयः अहं पुनः पुनः शुभकामना वितरन् स्वकीयं वक्तम् अत्र संहरामि। नमो नमः। कदाचित् काव्यपाठाय मम मत्कृते अवसरः परस्तात् स्यात् इति मन्ये। धन्यवादाः। गोष्ठीयम् एवमेव प्रचलताम्, आरभ्यतां पुनः।
इति अहं प्रार्थये। आचार्याः अत्यन्तं प्रमुदिता वयं भवतां वर्धापनवधोभिः भवदनुज्ञया तथा अग्रे नियुज्यते। तथेदानीम् आचार्याः महाकवयः प्रोफेसर् अभिराजराजेन्द्रमिश्रमहोदयाः प्रार्थ्यन्ते। राजेन्द्रमिश्रनामानः अभिराजोपनामकाः त्रिवेणीकविसम्राजः पद्मश्रीपरिमण्डिताः वाल्मीकिवाचस्पतिविश्वभारतीसम्मानभाजः कवितासहस्रिणः शिम्लास्थिताः गीतधियः सभामिमाम् उद्घाटयेयुः वचसां विलासैः इति। आचार्याः इमां सभां भवन्तः उद्घाटयन्तु इति विनयेन प्रार्थयामः। आचार्याः कवयः। मान्याः विद्वज्जनाः अस्माकं सर्वेपि चिरपरिचिताः सुहृदवर्याः अथ च यथा मया श्रुतम् अत्र तावद् वर्तन्ते महातपस्विनः आचार्याः अस्यां संगोष्ठ्यां सर्वान् प्रणम्य ये च कनिष्ठाः वर्तन्ते तेभ्यः आशीर्वचनं वितीर्य अस्मिन् अवसरे किञ्चित् कथयितुम् इच्छामि। बन्धवः, मम इयं तावत् सुखदानुभूतिः वर्तते यत् संस्कृतभाषा इदानीं स्वलोकप्रियतायाः धूरि विद्यमाना वर्तते। यथा रामायणे भगवान् पवननन्दनः मारुतिः रावणं बोधयति यत् अये मूर्ख, किं त्वं देवनदीमपि सामान्यां नदीम् एव जानासि? किं त्वं कल्पवृक्षं सामान्यं वृक्षम् एव जानासि? तेनैव प्रकारेण बन्धो अहमपि तावत् कथयितुम् इच्छामि यत् अस्माकं राष्ट्रे भारते ये खलु असंस्कृतज्ञाः जनाः, संस्कृतज्ञानविरहिताः जनाः संस्कृतभाषां केवलं भाषाम् एव जानन्ति, पारस्परिक संवादस्य भाषाम् एव जानन्ति, ते तावत् सर्वथा अज्ञाः एव वर्तन्ते। यतोहि संस्कृत भाषा भारतस्य अन्याः भाषाः इव न केवलं मिथो व्यवहारस्य भाषा एव, अपितु इयं भाषा मर्त्यामर्त्य संस्कृत्योः संपर्क भाषा वर्तते। अस्मादेव कारणात् देवभाषा इति एवमुच्यते। यदि देवाः वर्तन्ते तर्हि देवानामपि कयाचित् भाषया वर्तितव्यम् एव। तर्हि सा का भाषा वर्तते देवानाम्? इयं संस्कृत भाषा एव देवभाषा आसीत् अस्ति च। अतएव देवभाषया एव मंत्रमाध्यमेन एव दीयमानं सर्वं ते देवाः गृह्णन्ति, ते प्राप्नुवन्ति, न तावत् अन्यया कयाचित् भाषया दीयमानम् इति मम विश्वासः वर्तते। यद्यपि भारतस्य यावत्याः भाषाः वर्तन्ते ताः सर्वाः प्रति मदीया अतितरां तावत् श्रद्धा वर्तते। यतोहि प्रायेण सर्वाः एव भाषाः संस्कृतभाषायाः कुक्षितः एव निर्गताः सन्ति। अतएव
न कापि भारतीया भाषा संस्कृतस्य विसंवादिनी, सर्वाः एव भाषाः संवादिन्यः एव वर्तन्ते। तथापि संस्कृत भाषायाः किंचित अपरम एव वैशिष्ट्यं वर्तते, यत् वैशिष्ट्यं वयं संस्कृतज्ञाः एव जानीमः अनुभवामश्च। अथ च इदमपि तावत् कथयितुम् इच्छामि यत् अस्माभिः सर्वैः स्वकीयः प्राक्तनः इतिहासः पठितः। अस्माभिः पठितं यत् शकारेः विक्रमस्य राजसभायाम् एतावन्तः पंडिताः कवयः आसन्। पुलकेशिनः सभायाम् एतावन्तः पंडिताः आसन्। विष्णुवर्धनस्य सभायाम् एतावन्तः कवयः आसन्। यशोवर्मणः सभायाम् एतावन्तः कवयः आसन्। मालवेश्वर भोजस्य सभायाम् एतावन्तः कवयः आसन्। एतादृशी कापि परंपरा अस्माकं राष्ट्रे वर्तते, परन्तु प्रसिद्धाः कवयः ये वर्तन्ते अस्माकं राष्ट्रे, कालिदास प्रभृतयः, ते तावत् एकस्मिन् एव कालखण्डे न सञ्जाताः। कालिदासः कदा समुत्पन्नः, भवभूतिः कदा समुत्पन्नः, बाणभट्टः कदा समुत्पन्नः, सर्वेषां मध्ये प्रभूतम् अन्तरं वर्तते। परन्तु इदम् अस्य युगस्य सौभाग्यं वर्तते यत् कालिदास सदृशाः, बाणभट्ट सदृशाः, भवभूति सदृशाः प्रायेण सप्ताष्टमिताः कवयः एकस्मिन्नेव कालखण्डे इदानीं भारते विलसन्ति वर्तन्ते। एकतः वर्तन्ते अस्माकम् अग्रजपादाः डॉक्टर रमाकांत शुक्ल महोदयाः, अपरतश्च वर्तन्ते प्रोफेसर राधावल्लभ त्रिपाठी महोदयाः, अपरतश्च वर्तन्ते हर्षदेव माधव महोदयाः। अनेन प्रकारेण कियन्ति तावत् नामानि अत्र कथयिष्यामि, परन्तु सर्वेपि तावत् लोकप्रियतायाः धूरी वर्तन्ते। सर्वेपि तावत् रचना कर्मणः पराकाष्ठां स्पृशन्ति। ते सर्वेपि कवयः इदानीं तावत् भारते सहैव विलसन्ति, युगपदेव विलसन्ति। इत्यहो आश्चर्यम्, इत्यहो आश्चर्यम्। यावन्तः कवयः सहस्रमिते युगे अपेक्षिताः आसन्, ते सर्वेपि कवयः इदानीम् एव तावत् केरलस्य अस्मिन् मञ्चे दृश्यन्ते। एतत् कृते अस्माकं ये मित्रवर्याः वर्तन्ते, डॉक्टर मुरली माधवन महोदयाः अस्माकं मध्ये अतीव प्रीततराः, अतीव तावत् आकांक्षिताः मित्रवर्याः। तेभ्यः स्वकीयं वर्धापनं प्रस्तौमि, स्वकीयं वर्धापनं, स्वकीयम् आशीर्वचनं, यतो हि वरिष्ठोऽस्मि, अत एव तेभ्यः स्वकीयम् आशीर्वचनं तावत् प्रयच्छामि। बन्धवः, इदं केरलम् अस्माकं समेषां कृते प्रतिष्ठायाः भूमिः वर्तते। यतो हि प्राचीन कालादेव अस्य राज्यस्य महती प्रतिष्ठा आसीत् संस्कृत भाषायाः क्षेत्रे। अत्र संजाताः महाकाव्यकाराः, अत्र संजाताः भक्तकवयः, भगवतः श्रीकृष्णस्य इयं तावत् लीला भूमिः वर्तते। अत्रैव तावत् गुरुपवनाधीश्वर मंदिरम अत्रैव वर्तते, यत्र भगवतः कृष्णस्य स्थापना देवगुरुणा बृहस्पतिना भगवतः पवनस्य निर्देशेन तावत् कृतः वर्तते। एतादृशम् अद्भुतं मन्दिरम्, अस्मिन्नेव मन्दिरे भगवान् श्रीकृष्णः चतुर्बाहुधरः दृश्यते। अन्यत्र कुत्रापि तावत् निखिले भारते अन्यत्र कुत्रापि ईदृशः विग्रहः न वर्तते। अहो तस्य विग्रहस्य सकृतं तावत् दर्शनम् अवाप्य अस्माकं जन्म सार्थकं जातं। परन्तु ये तत्र नारायण प्रभृताः नारायणीय रचनाकाराः ये तत्र निरन्तरमेव तावत् निवासं कृतवन्तः, तेषां कीदृशं भाग्यम् आसीत्। अत्रैव सञ्जातः बिल्वमङ्गलः, यस्य कवितायां
कीदृशं लालित्यं वर्तते, कीदृशम् अमृततत्त्वं वर्तते भवन्तः सर्वे जानन्ति। यत् गीतगोविन्दम् अथ च कृष्णकर्णामृतम् एतत् ग्रन्थद्वयम् एतत्र गीतकाव्ययुगलं विहाय संस्कृत भक्तिकाव्ये किञ्चिदपि तावत् न अवशेक्ष्यते इति मम तावत् निष्ठा वर्तते। किं पुनः अत्र तावत् न केवलं बिल्लुमङ्गलस्य कृष्णकर्णामृतम् एव अपितु लघु कर्णामृतकारः गोविन्दभट्टोऽपि तावत् केरले एव सञ्जातः। तस्य विषये मया प्रकाशनं कृतं साहित्य अकादमी पत्रिकायां, मन्ये भवद्भिः सर्वैः पठितं वर्तते। तर्हि केरलस्य कियती प्ररोचना क्रियेत, केरलस्य कियत् यशः क्रियेत, केरलं विहाय लघु राज्यं वर्तते, परन्तु अस्माकं निखिलस्यापि भारतवर्षस्य मुकुटमणिः सञ्जायते। तादृशे राज्ये तादृशे प्रान्ते भवन्तः सर्वे विलसन्ति। अस्माकं मित्रवर्याः भवतः सर्वान् प्रति निखिलस्यापि राष्ट्रस्य संस्कृतज्ञानां महती प्रीतिः वर्तते। अहं तावत् सविशेषं केरलं स्मरामि, यतोहि वारं वारं अस्माकं मित्रवर्याणां मुरली माधवन महोदयस्य कृपया तत्र तावत् शंकराचार्य विश्वविद्यालये आगन्तुं मया अवसरः लब्धः। तत्रत्याः सर्वेपि बालकाः परिचिताः वर्तन्ते। अनेके बालकाः मम साहित्यम् अधिकृत्य शोधकार्यमपि कुर्वन्ति। अतएव मम कृते यशोभूमिः वर्तते, मम कृते तावत् प्रतिष्ठायाः भूमिः वर्तते, मैत्री भूमिः वर्तते, पांडित्य भूमिः वर्तते। तां भूमिं भूयो भूयः प्रणमामि। अस्य मांगलिक्यस्य सर्वथा तावत् मंगलप्रपूर्तिं कामये इत्येव कथयित्वा इदानीं विरमामि। धन्यवादः। पाञ्चायते श्रेष्ठाः कविश्रेष्ठाः वयं भिन्नाश्रिताः भवन्ति। भवतां वचोविलासैः वयं मुक्ताः अभूम। अथ केन्द्रीयसंस्कृतविश्वविद्यालयस्य कुलपतीन् प्रार्थये गैर्वाण्याः पोषणायैव बद्धकक्षाः महोदयाः आचार्याः सुब्बरायाख्याः जाग्रतो ये दिवानि सन्ति। विशिष्टातिथयो यूयं शोभयध्वं गिरां सृजा सारस्वताक्षकाव्यस्य समुपाहरणेन च। आचार्याः सुब्बरायलु महोदयाः भवन्तः अस्मान् अनुगृह्णन्तु इति प्रार्थये। सर I think he is not available. What happened? Could not find him. Not the connection has gone. प्रविष्टाः आसन्। I will call him now. Sir, please join, sir. Your name has been called. Yeah.
Yes, he is done. He is just done. राष्ट्रीय संस्कृत संस्थानस्य कुलपतयः केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतिपदे विराजमानाः प्रोफेसर के.वी. सुब्रायुडु महोदयाः प्रार्थ्यन्ते वचोभिः अस्मान् अनुगृह्णन्तु। दैवारण्या पोषणायैव बद्धगच्छाः महोदयाः आचार्याः सुब्रायाख्याः व्याघ्रतोये दिवानिशं विशिष्टातिथैरो यूयं शोभयत्वं गिरां सुगजा सारस्वताख्य काव्यस्य सम्भुवाहरणेन च। आचार्याः भवन्तः अस्मान् प्रीणयन्तु। ओम नमो ब्रह्मादिभ्यो ब्रह्मविद्या संप्रदाय कर्तृभ्यो वंश ऋषिभ्यो महद्भ्यो नमो गुरुभ्यः। ओम नीलाचल निवासाय नित्य परमात्मने बलभद्र सुभद्राभ्यां श्री जगन्नाथाय ते नमः। ओम सरस्वती नमस्तुभ्यं वरदे कामरूपिणे विद्याभ्यासं करोम्यत्र सिद्धिर्भवतु मे सदा। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। ओम तत्सत्। ओम प्रातस्मरणीयाः अस्माकं अधिष्ठानदेवताः एवं विद्याधिष्ठानदेवता माता सरस्वती अस्य कार्यक्रमस्य अध्यक्षवर्याः समादरणीयाः अस्माकं गुरवः भूतपूर्वकुलपतयः प्रोफेसर राधावल्लभ महाभागाः कुलपतिचराः सम्पूर्णानन्दविश्वविद्यालयस्य कविषु पितामहः प्रोफेसर अभिराजराजेन्द्र मिश्र महाभागाः एवं अन्ये अत्र कार्यक्रमे समागताः देशविदेशे विराजमानाः कवयः अस्य कार्यक्रमसञ्चालकाः विष्णुमहोदयाः सारस्वतकाव्य निर्मातारः इति वक्तुं शक्यते। सर्वेभ्यो नमो नमः। संस्कृतसप्ताह समये उत्मेलनं सम्पूर्ण भारतदेशस्य विश्वस्य वा एकत्रीकरणं महत् कार्यमिदं। तत्र ममापि प्रवेशः भाग्योदयाय इति चिन्तयामि। ज्येष्ठानां श्रेष्ठानाम् आशीर्वादाः सदा भवन्तु। कविता किं वक्तुं शक्यते, महान्तः श्रेष्ठाः ज्येष्ठाः कवि पितामहः इति वक्तुं शक्यते। अस्माकं शुक्लमहाभागाः रमाकान्त शुक्लमहाभागाः एतेषां सन्निधिः अत्र प्राप्ता। कविता आदिकवि कालिदास वक्तुं शक्यते अथवा वाल्मीकि इत्यपि वक्तुं शक्यते व्यावहारिकरूपेण, किन्तु वास्तवरूपेण कवि कः कविः यदा प्रश्नो जातः सरस्वती सम्मुखे कविर्दण्डी इति माता सरस्वती उक्तवती। तदा कालिदासः उक्तवान् कोऽहं दण्डी, अहं कः, साक्षात् सरस्वती स्वरूप एव अस्ति इति तादृशसामर्थ्यं कवीनां साक्षात् सरस्वती स्वरूपत्वम् उक्तमस्ति। अस्माकं दर्शनशास्त्रेषु कवि कः इति उच्यते चेत् कविर्मनीषी परिभू स्वयंभू ज्ञाता तत्त्वतो अर्थां वेदात् शाश्वतेभ्यः समाप्य इति। कविर्मनीषी जो परमात्मा अस्ति स एव कविः। कविर्नाम क्रान्तदर्शी सर्वव्यापकः स कविः अस्ति। तो परमात्मा स्वयं अत्र कविः।
तद्वत् येषामेव स्वरूपं प्रतिपादकं यदस्ति कवित्वं यत्र यत्र दृश्यते तत्र सर्वत्र परमात्मनः अंशः विद्यते एतेषां कविषु इति वक्तुं शक्यते। साक्षात् एते तत्सम्बन्धेन एव कवयः सर्वे। संस्कृतभाषा अस्माकं पितृभाषा इत्यहं वदामि। सर्वेषां प्रान्तीयानां स्वकीयप्रान्तीयभाषा अस्ति वा मातृभाषा। संस्कृतभाषा कस्य भाषा अस्ति? मातृभाषा। कस्यापि मातृभाषा इति वक्तुं न शक्यते। अत्र सर्वासां भाषाणां जननी इति अस्माभिः अङ्गीक्रियते। तथापि अस्माकं पितरः सन्ति ऋषयः महर्षयः, तेषामेव भाषा अस्माकं संस्कृतभाषा अस्ति। तदेव विवाहादि कार्ये सर्वत्र गोत्र सम्पादने उच्यते। भारद्वाजगोत्रः वाल्मीकिगोत्र इति ऋषीणामेव गोत्र तत्र भवति। तेषां भाषा अस्ति संस्कृतभाषा। सा भाषा व्यावहारिकी आसीत् प्राचीनकाले। अत एव भोजराजन् उक्तं यो न जानाति संस्कृतं यो न जानाति संस्कृतं मद्राज्यात् बहिस्सः। संस्कृतं न जानाति अस्मात् देशात् बहिर्गच्छतु, एतादृश शासनमासीत् तस्मिन् समये। अनेन ज्ञायते भाषा व्यावहारिक भाषा सार्वजनिक भाषा आसीत्। तस्य सप्ताहः अधुना अत्र सञ्चाल्यते, अन्तिमदिवसमस्ति। सा भाषा भारती भाषा तु भारतपुंसः अमरकोशमध्ये ब्राह्मीति भारती भाषा निर्वाग्वाणी सरस्वती इति। भारती साक्षात् संस्कृत्याः भाषायाः नाम अस्ति। तस्याः भारत्याः इमे इति भारतीयाः जन्मतः वयं संस्कृतसम्बद्धाः स्मः। भारतीयसम्बन्धेन वयं सर्वे। अतः यथा तिलकमहोदयेन उक्तं स्वातन्त्र्यं मम जन्मसिद्धाधिकारः इति, तद्वत् संस्कृतभाषायाम् अधिकारः अस्माकं जन्मसिद्धः अस्ति इत्यत्र नास्ति सन्देहः। अतः नाम्ना एव अस्माकं भारतीयत्वम् आगतम्। अतः सर्वेपि जन्मतः एव बाल्यतः एव संस्कृतभाषां पठन्तु इत्येव सिद्ध्यति। अतः प्रातःकाले आरभ्य मातरः सन्ति, ते संस्कृतं जानन्ति चेत् ते बाल्यकालादेव संस्कृतं बालानां बुद्धौ स्थापयन्ति। यथा मदालसा उक्तवती शुद्धोऽसि बुद्धोऽसि निरञ्जनोऽसि स्मृतारतया परिवर्तितोऽसि संसारस्वप्नां त्यज मोहनिद्रां मदालसा वाच मोहाच। तस्य बाल्यकालादेव तादृश ज्ञानं संस्कृतमाध्यमेन स्थापयति बुद्धौ। तद्वत् अधिकतया अस्माकं कर्तव्यमस्ति मातृदेवतानां कृते संस्कृतभाषा आवश्यकी अस्ति। तेन सर्वदा सर्वत्र प्रचारप्रसारः कर्तुं शक्यते संस्कृतभाषायाः। अतः युष्माकं कवीनां ज्येष्ठानां सभानां कुलपतीनां कुलपतिचराणां किं वक्तव्यं सर्वेभ्यः धन्यवादान् विक्रिय संस्कृतभाषा मृतभाषा नास्ति। अस्माकम् अभिराजेन उक्तमस्ति मर्त्य अमर्त्यै देववाणी इति स्वयमेव अत्रापि अस्माकं संस्थाप्यस्य देववाणी देवतानामपि वाणी अस्ति। मरणानन्तरं यः कोऽपि गच्छति स्वर्गलोके वा नरकलोके वा अत्रापि ते पृच्छन्ति कस्मात् आगतोऽसि। संस्कृतभाषया समाधानं कर्तव्यं भवेत्। तावत्पर्यन्तमेव अपि संस्कृतभाषा अभ्यसनीया। अतः संस्कृतभाषा महत्त्वं जन्मतः मरणपर्यन्तं मरणानन्तरमपि भूतानामपि भाषाया Sir, please
Hello, mute it. Just unmuted. Professor Subraidu, it is mute, I think so. Yeah. Please on it. Please on the mic. Okay, now it is working. Now it is working. बहुमुक्तमया एतावत्पर्यन्तं सङ्घातन्यायभारः सर्वे सन्त्यत्रैव म्यूट् आसीत् वा आरम्भतः मुख्यमासीत् इदानीमेव म्यूट् जातम् नमस्ते महोदय इदानीमेव सर्वं श्रुतम् अस्ति सर्वं साधु श्रुतम् सर्वं श्रुतम् अस्माभिः म्यूट् जातं वा अन्ते म्यूट् जातम् ओ समीचीनम् अद्य एतावत्पर्यन्तं परिश्रमेण युक्तं तत्सर्वं गतमिति अहं चिन्तयामि न तथा न बस भवद्भिः संस्कृतं पितृभाषात्वेन यदुक्तं तदन्तं वरे तावत् अस्माभिः श्रुतम् अस्माभिः श्रुतं केवलम् एकनिमेषे एव तत्र विग्रहः सञ्जातः एकनिमेषः समाप्तसमयः आसीत् तत्र संस्कृतभाषा मृतभाषा इति मया उक्तं मृतानामपि या भाषा सा मृतभाषा जनाः दिवङ्गताः येषामपि इयं भाषा उपयुक्ता भवति अतः मृतभाषा कथनेनापि अस्माकम् आपत्तिः नास्ति मृतानामपि या भाषा सा मृतभाषा जन्मादारभ्य मरणानन्तरमपि श्राद्धादिकर्मसु संस्कृतभाषा एव भवति यस्यां भाषायां सर्वाणि मानवानां कर्माणि जातकर्मादीनि श्राद्धकर्मादीनि सम्पाद्यन्ते यस्यां भाषायां सा भाषा तस्य देशस्य राष्ट्रभाषा भवितुमर्हति इयमेव अमेरिका मध्ये गच्छतु जर्मनी मध्ये गच्छतु कुत्रापि गच्छतु तेषां सर्वाणि कर्माणि स्वकीयभाषया एव सम्पाद्यन्ते अतः सा भाषा तेषां राष्ट्रभाषा भवति अस्माकं देशे सर्वाणि कर्म सम्पाद्यन्ते संस्कृतभाषया जाति भेद वैद्येन सर्वेषु जातिषु सर्वेभ्यः जनेभ्यः विपयुक्ता अस्ति अस्माकं संस्कृतभाषा सा भाषा राष्ट्रभाषा कथं न भवेत् इति विचारणीयम् अस्माकं ततः पूर्वं राष्ट्रीयसंस्कृतसंस्थानम् आसीत् लिखितं पञ्चदश विश्वसंस्कृतसम्मेलनं जातं समये तदा अधुना केन्द्रविश्वविद्यालयरूपेण आगता तद्वत्क्रमेण शनैः अस्माभिः प्रयत्नं यदि चेत् अवश्यम् इयं भाषा राष्ट्रभाषारूपेण अङ्गीकर्तुं शक्यते तदर्थम् अस्माकं प्रयत्नः भवितव्यः एवमेव संस्कृतभाषाविषये विद्वांसः सर्वे इयं महान् परिश्रमः महान्तपरिश्रमं कुर्वन्ति इति वक्तव्यं युष्माकं सम्मुखे अहं तु बाला एव के वि सुब्बरायुडु मीन्स् बालसुब्बरायुडु बाला मीन्स् युष्माकं सन् हम आशास्महे इति विराम अधुना विरम्यते मम भाषणं किन्तु लोकार्पणं इति अधुना एतैः विष्णुमहापाद इति उक्त्वा सर्वेभ्यः इति धन्यवादान् वितीर्य विरमामि आशीर्वादार्थं सर्वदा सन्निहितोऽस्मि इति चिन्तयन्तु धन्यवादः पुस्तकं तस्य प्रकाशनं काव्यस्य महाकाव्यस्य प्रकाशनं करणीयम् विष्णुनम्बूदिरी महाभागाः अस्माकं सञ्चालकाः शाला विश्वविद्यालयस्य तत्र अकाडेमिक् कौन्सिल् वरिष्ठसदस्याः
तैर्विरचितं काव्यं वर्तते सारस्वतं। तस्य सारस्वतं महाकाव्यं तस्य लोकार्पणम् अधुना भविष्यति। तत्र प्रोफेसर सुब्बरायुडु महाभागैः ये अधुना प्रभारी कुलपतिः भवति राष्ट्रीय संस्कृत संस्थानस्य केन्द्रीय विश्वविद्यालयस्य तेषां करकमलेन अस्य लोकार्पणं भविष्यति। अस्य कृते प्रार्थ्यते मया। धन्यवादाः। सप्रमोदं तेषां महाभागानां ज्येष्ठानां श्रेष्ठानां काव्यग्रन्थस्य लोकार्पणं मया अधुना क्रियते। युष्माकं सम्मुखे अहमेव बालयति उक्तमस्ति। ज्येष्ठानाम् आशीर्वादेन तस्य ग्रन्थस्य प्रचारः प्रसारः तस्य ज्ञानमपि सर्वेषु गच्छतु इति अहं लोकार्पणं करोमि। धन्यवादाः। अस्तु, अधुना अस्माकं संस्थाने सप्ताहस्य समाप्तिकार्यक्रमः आरभ्यते। तत्र अहं गच्छामि। अधुना पृच्छामि मेलने अहं पृथक् रूपेण। अस्तु अस्तु, धन्यवादः। बंद कर। अस्माकं मुरलीमाधवन् महाभागाः न विस्मरन्ति माम्। आवयोः सम्बन्धः तादृशः, सुहृद्बन्धः तादृशः वर्तते। प्रथम तत्र नियुक्तिः केरलमध्ये आसीत्। एवमेव अशीतः तादृश मधुरस्मरणा अधुनापि वर्तते। न काशीनगरं केरलायाः का धन्यवादः। सर्वेभ्यः अहं धन्यवादाः विरमामि। अत्यन्तं धन्यवादः। विशिष्य मत्पक्षतः विशेषेण धन्यवादः समर्प्यते आचार्याः। यतः विष्णु नमस्कारः। बंद करो भाई। अस्तु सर, अस्तु सर, अस्तु सर। इकट्ठा हो गया। तेषाम् आशीर्वचनैः विशिष्टातिथि वचोभिः वयं धन्याः कृताः। अधुना अस्माकं परमादरणीयाः श्रीकरणाः स्वयं कवयः ते पुष्पाञ्जलिस्वामियार् इति कीर्त्यते। श्रीपद्मनाभपादाब्जे चेतः पुष्पाञ्जलिं सदा वितन्वतः स्वामिपादान् प्रार्थयेऽहं कृताञ्जलिः। सभां कवीनपि वचस्तीर्थमभ्युक्ष्य निर्मलान् प्रसन्ना अनुगृह्णन्तु आचार्या इव शङ्कराः। श्रीचरणाः भवन्तः काव्येन वा चमत्कारी वाक्यैर्वा अस्मान् अनुगृह्णन्तु। श्रूयते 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 श्रूयते। अत्र पुण्यदिने कान्दलूरु शाखया समायोजितायाम् अत्र कविगोष्ठ्यां पण्डितगोष्ठ्यां भागं कर्तुम् अवसरः लब्धः इति आत्मानं धन्यं मन्ये। तत्र भागेभ्यः अत्र आगत्य ये भागं कृतवन्तः सन्ति तेभ्यः सर्वेभ्यः धन्यवादाः। अतः द्वित्रिदिनैः पूर्वमेव उक्तोऽस्ति मुरली माधव आचार्यैः
अत्र मया भागः कर्तव्यः इति अतः मया तदा तदा किञ्चित् किञ्चित् लिखितं किन्तु तत् सर्वं तृश्शूर्मध्यममठे त्यक्त्वा इव अत्र सहसैव आगतवान् अतः अत्र काव्यम् आलापनाय न आनीतं तथापि यत्किमपि विषयमधिकृत्य कानिचित् पद्यानि मया लिखितानि तत्र तदा तदा लिखितानि कानिचित् तानि दत्य पठ्य भवन्तः श्रुत्वा सन्तोषं प्राप्नुवन्तु इत्यभ्यर्थये। प्रथमं तावत् कविवर्यं यतिवर्यं च नमस्कृत्य पठामि। चिराय धातुरसनाग्रनर्तकी सरस्वती यद्रसनाग्रनर्तनाद अबोभवीदेधितकीर्तिरत्र सा जगद्गुरुं यदि वर्यमाश्रये। चिराय धातुरसनाग्रनर्तकी सरस्वती यद्रसनाग्रनर्तनाद अबोभवीदेधितकीर्तिरत्र सा जगद्गुरुं यदि वर्यमाश्रये। नूतन माध्यमद्वारा कयाचित् प्रतिभया प्रचालितां नारायणीय कक्षां श्रुत्वा गुणदोष निरूपण तस्याः कक्षायाः गुणदोष निरूपणेन किमपि लिखितं तदेव अद्य श्रावये। श्रीमन्नारायणीयस्य तु विवृतिमितः वाणीमुखेन्दोरिव करविलसद्वल्लकी गीतसारं भूयो भूयस्खलन्तीमनुपदमपि यां साधवो विष्णुपद्या गाहन्ते हन्त वेणीमिव सुबहुविधैः धूसरां धूलिजालैः। त्वल्सूक्तो यद्यापदेत्त्वापि दोषः केनाप्युच्चैर्जन्यते जातुनासौ। दोषो ह्येकः सन्निपाते गुणानां मज्जत्यङ्गो रश्मिजाले शुभेन्दोः। सन्त्यत्र पुण्यसरितो भुवनं पुनाना गीताश्रुतौ च शतशश्च तथापि सर्वे निःश्रेणिकां ननुतिवः कथयन्ति तामेवोच्चैर्ध्वनीमिह महेश्वरमौलिमालां यदि गिरामधिपासमुपास्यते विदुषियानुभिश्च मुहुस्त्वया विनतकल्पलता भविता भवत्सहचरीह चैयुधानिशम् मदिमदीह मुखा पुरुहश्च ते विगलितां मधुसंवितवाङ्मयीं सुमनसः किमु यां लिहते मुहुः नवसुधां वसुधातललोचराम् विवृणोषि यदि ह्येवं सौन्दर्य